सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। अष्टमस्य दशकस्य षष्ठः श्लोकः। तवैव वेषे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा। पदच्छेदः। तव एव वेषे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा। अन्वयः। भुवने जलैकशेषे सति तव एव वेषे फणिराजिशेषे त्वम् आनन्दसान्द्रानुभवस्वरूपः सन् स्वयोगनिद्रा परिमुद्रितात्मा शेषे स्म। त्वं शेषे स्म। भगवान् शयनं कृतवान्। कदा कुत्र कीदृशः सन् इति पठामः। भुवने लोके जलैकशेषे सति शिष्यते इति शेषः। जलैकशेषे जलम् एकः शेषः यस्मिन् तस्मिन् भुवने जलमात्रशेषे सति इति भावः। तव एव वेषे तव एव भगवतः विष्णोः एव एवकारेण इतरव्यवच्छेदः विष्णोः एव न अन्यस्य। तव एव वेषे अंशभूते विष्णोः अवस्थाभेदरूपे तव एव रूपान्तरे। तवैव शेषे इत्यपि पाठभेदोऽस्ति। तवैव वेषे फणिराजिशेषे फणिनां राजि फणिराट् तस्मिन् नागश्रेष्ठे नागराजे क्विप् प्रत्ययान्तशब्दः। फणिराजि शेषे अनन्ते अनन्ताख्ये अनन्तरूपे आदिशेषे त्वं भगवान् विष्णुः शेषे स्म शयितः अभूः। शयितस्य भगवतः अवस्थां दर्शयति। आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा इति। आनन्दसान्द्रानुभवस्वरूपः आनन्दघनानुभूतिरूपः आनन्देन सान्द्रः यः अनुभवः ज्ञानं स एव स्वरूपं यस्य सः परमानन्दघनीभूतज्ञानस्वरूपः सम्यक् ज्ञानं तद्रूपः सच्चिदानन्दस्वरूपः सन् स्वयोगनिद्रा परिमुद्रितात्मा स्वस्य योगः स एव निद्रा योगनिद्रा तया स्वीयया योगनिद्रया परिमुद्रितः लाञ्छितः आत्मा स्वरूपं यस्य सः तथा। योगः अर्थात् स्वस्वरूपानुसन्धानं तेन सम्यक् लाञ्छितस्वरूपः। स्वरूपानुसन्धानमेव निद्रा स्वपनं। योगनिद्रां कुर्वन् आदिशेषे शेषे स्म शयितः अभूः। अशयिष्ठाः शीङ् स्वप्ने इत्यस्मात् लटि आत्मनेपदे मध्यमपुरुष एकवचनं। लट् स्मे इति सूत्रेण स्मशब्द उपपदे भूत अनद्यतनपरोक्षे लट् प्रत्ययो भवति। सान्द्रानन्दैकस्वरूप अनुसन्दधानः सन् आदिशेषे शेषे स्म। भागवते तृतीये स्कन्धे अष्टमे अध्याये उच्यते उदाप्लुतं विश्वमिदं तदासीत् यन्निद्रया आमीलितदृङ् न्यमीलयत् अहीन्द्रतल्पे अधिशयान एकः कृतक्षणः स्वात्मरतौ निरीहः। अहीन्द्रतल्पे आदिशेष शय्यायाम् अधिशयानः एकः सहायरहितः स्वात्मरतौ
कृतक्षणः निरीहः प्रवृत्तिरहितः भगवान् यत् यदा निद्रया योगनिद्रया न्यमीलयत् आमीलितदृक् आसीत् तदा इदं विश्वम् उदाप्लुतं जले निमग्नम् आसीत्। लोके जलमात्रशेषे सति भगवतः विष्णोः एव अंशभूतस्य नागश्रेष्ठस्य अनन्तस्य उपरि भगवान् आनन्दघनीभूतज्ञानस्वरूपः सन् योगनिद्रामाश्रितः अभवत् इति सारः। तवैव वेषे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं। धन्यवादः।